दशकं 28 लक्ष्मी स्वयंवरम् अमृतोत्पत्ति गरलं तरलानलं पुरस्ताद् जलधेरुद्विजगाळकाळकूडम् अमरस्तुतिवादमोदनिघ्नो गिरिशस्तन्निपबौ भवत्प्रियार्थम् विमधत्सु सुरासुरेषु जाता सुरभिस्तां ऋषिषु न्यधास्त्रिधामन् हयरत्नमभूदधे भरत्नं द्युतरुश्चाप्सरस सुरेषु तानि जगदीश भवत्परा तदानीं कमनीया कमला बभूव देवी अमलामवलोक्य यां विलोलः सकलोऽपि स्पृहयां बभूव लोकः त्वयि दत्तहृदे तदैव देव्यै त्रिदशेन्द्रो मणिपीठिकां व्यतारीत् सकलोपहृताभिषेचनीयैः ऋषयस्तां श्रुतिगीर्भिरभ्यषिञ्जन् अभिषेकजलानुपातिमुग्ध त्वदपाङ्गैरवभूषिताङ्गवल्लीं मणिकुण्डलपीतचेलहार प्रमुखैस्ताम् अमरादयोन्वभूषन् वरणस्रजमात्तभृङ्गनादां दधती सा कुजकुम्भमन्धयाना पदसिञ्चितमञ्जुनूपुरा त्वां कलिदव्रीळविलासमाससादा गिरिशद्रुहिणादिसर्वदेवान् गुणभाजोऽप्यविमुक्तदोषलेशान् अवमृश्य सदैव सर्वरम्ये निहिता त्वय्यनयापि दिव्यमाला पुरसा तरसा ममानिधैनां भुवनानां जननीम् अनन्यभावां त्वदुरो विलसत्तदीक्षणश्री परिवृष्ट्या परिपुष्टमास विश्वम् अतिमोहनविभ्रमा तदानीं मदयन्ती खलु वारुणी निरागाद् तमसः पदवीमदास्त्वमेनाम् अतिसम्माननया महासुरेभ्यः तरुणाम्बुजसुन्दरस्तदा त्वं ननु धन्वन्तरिरुत्थितोऽम्बुराशे अमृतं कलशे वहन्कराभ्याम् अखिलार्थिं हर मारुतालयेश। ॐ श्रीलक्ष्मीनारायणाय नमः। ॐ श्रीलक्ष्मीनारायणाय नमः। ॐ श्रीलक्ष्मीनारायणाय नमः।